क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये श्रीरुद्राय नमः पातालभोगेश्वराय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः विघ्नराजाय नमः अंगनाधिपाय नमः ओम धूमकेतवे नमः अंगनाध्यक्षाय नमः फालचंद्राय नमः ओम गजाननाय नमः वक्रतुंडाय नमः शूर्पकर्णाय नमः ओम हेरम्बाय नमः स्कंदपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः पातालनभस्थलान्तभुवन ब्रह्माण्डमा विस्फुरज्योतिस्फाटिक लिङ्गमौलिबलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतलोकमीशमुनिसमृद्रा नवाकाञ्जपन् धियायेदीप्सितसिद्धये धृतिपदं विप्रोऽभिषिञ्चेच्छितं ब्रह्माण्डव्याप्तदेहा भसत हिमरुचा भासमानां जङ्गैः कण्ठेकाराः कवर्जाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषाः प्रणतभयहराः शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ॐ नमः शिवाय ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रश्च मे श्रेयश्च मे वृत्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे दत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे दुर्भिक्ष मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लजश्च मातञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषाच मे सुदिनञ्च मे ॐ नमः शिवाय ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत विषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः यामि शृङ्गिरिशन्तहस्ते बेभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरुमाहिगुंसीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो आध्यवोचदधिवक्ता प्रथमो दैव्याभिषपो अहीकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्र अरुण उत बभ्रस्वमङ्गलः वस्त्रं बभ्रस्वमङ्गलः ये चेमागुं रुद्रा अभितो दीक्षश्रिताः सहस्र सो वै शागुं हेड ईमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे अथ ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः परमुञ्च धन्वनस्त्वमुभयो रात्रियोर्ज्या याश्च ते हस्त इषवः पराता भगवो वपा अपतत्य धनुस्त्वगुं सहस्राक्षात् शते सुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भवा विज्यन्धनः कपर्दिनो विशल्यो बाणवागुं उता अनेशन्नस्येषव आधुरस्य निषङ्गतिः याते हेतर्मीढस्तम हस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मजा परिभुज नमस्ते अस्त्वाय धायानातताय धृष्णवे उवाच
पादाभ्यामुदते नमो बाहुभ्यान्तवधन्वने परिते धन्वनो हेतिरस्मान् वृणश्च पुष्पतः आथोय विशुधस्तवारे आत्मन्विधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमः शिवाय। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिने स्तेनानां पतये नमो नमो निसङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाभिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमः शिवद्भ्यो नक्तञ्चरभ्यः प्रवृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रति दधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। ॐ नमः शिवाय। नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षौलकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यः स्वनिभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः। ॐ नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वभ्याय च नमः स्रोतस्याय च द्वीप्याय च। ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः
पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अपसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शरथाय च नमः शूराय च अपभिन्दते च नमो वर्मिणे च वरुथने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्थ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वृष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसत्याय च रथस्याय च नमः शुष्क्याय च हृद्याय च नमो लोप्याय च लप्याय च नमः ऊर्याय च सूर्ण्याय च नमः पर्ण्याय च पर्ण सज्याय च नमो भगरमाणाय च अभिखिनते च नमः आखिदते च प्रखिदते च नमः भक्तिकेभ्यो देवानागमहृदयेभ्यो नमो क्षीणकेभ्यो नमो चिन्वत्केभ्यो नमः अनुर्हतेभ्यः नमामि वत्केभ्यः द्रापयन्धस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनां माभैर्मारोमो येषां किञ्चनामवतु यातेर्द्रशिवा तनो शिवा स्वाहा भेषजी शिवार्द्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रातनामयस्तृथिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मुनराय जय पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽभ्यकं मानक्षन्त मुतमान उक्षितं मानवधीः पितरं मोतमातरं प्रिया मानस्तनगोर्द्रदैर्षः मानस्तकेतनये मान आयुषि मानो गोषमानो अश्वे शरीर्षः वीरान्मानोर्द्रभामितोऽवधीरः विस्मन्तो नमसा विधेमते आरात्ते भोघन उत पूरुषघ्ने क्षयद्वीराय नमस्मेते अस्तु रक्षा च नाथ च देव ब्रोह्यथा च शर्म यच्छ विबर्हाः स्तहि श्रुतं गर्तसतं युवानं मृगन्न भीम मुपहत्नुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः परनार्द्रस्य हेतृप्रणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामथवद्भ्यस्तु नश्वभीढ्वस्तकाय तनयाय मृडया मेढस्तमशिवतमशिवो नः सुमना भव परमे वृक्ष आयधन्निधाय परित्यम्बसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्राभिभूम्याः तेषागुं
सहस्रयोजने धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा सर्वातः क्षमाचराः नीलग्रीवा शितिकण्ठादिकपुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया शिखासर्पवर्धिनः ये अन्येषु विविध्यन्ते पात्रेषु भवतो जनान् ये पथान्वभिरक्षय ऐलभृता युयुधः ये तीर्थानि प्रचरन्त सतावन्तो निसङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रा पितश्चरे तेषागुं सहस्रयोजने धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथग्यान्येऽन्तरिक्षे ये दिव्ये सामन्नं वातो भरुषमिषवस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोऽर्थवास्तेभ्यो नमस्ते न प्रणयन्त ते यन्विष्मो यश्च न द्वे स्थितम्भो जम्भे दधामि ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे यमामृतात् ओं एते सहस्रमयतं वासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयुजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थरसुरुद्रो मा विशान्तकः तेनान्नेन नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः युम्नैर्वाजधरागतं वाजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च माधीतिञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे रक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोपं च मे शरीराणि च मे ॐ ज्यैष्ठ्यं च माभिमत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे पृथिमा च मे वृष्मा च मे द्राभया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे निष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुपं च मे सुपथं च मे अर्थं च माध्यश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भवश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सौश्च मे प्रसौश्च मे शीलं च मे लयश्च मे अर्थं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातिश्च मे दीर्घायुत्वं च मे नमित्रं च मे भगं च मे सदं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे संवृता च मे प्रियश्च मे रसश्च मे घृतं च मे मध्व च मे सख्यश्च मे सफेदिश्च मे कृशिश्च मे वृष्टिश्च मे चैत्रं च मे औद्भिद्यं च मे रजश्च मे राजश्च मे मुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गाश्च मे नरश्च मे श्यामकाश्च मे निवाराश्च मे ओम अस्मा च मे मृत्तिका च मे गरयश्च मे पर्वताश्च मे सुगताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रिपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे वीरधश्च मे औषधयश्च मे कृष्णपक्ष्यं च मे मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे वसच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गदश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे
बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अपुंसश्च मे रश्मिश्च मे दाभ्यश्च मे धीमतिश्च म वागुंसश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आन्द्रयनश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे वैश्वदेवश्च मे मैदिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मन्त्रदेयाश्च मे महेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रेवतश्च मे हारयोजनश्च मे युद्धमश्च मे बर्हिश्च मे वेदश्च मे धिष्णयाश्च मे श्रुतश्च मे तमसाश्च मे ग्रावाश्च मे स्वरवश्च मे उपरराश्च मे धशवने च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतभृच्च मे आधमनीयश्च मे आग्नेयधरञ्च मे हरिद्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे वचदाश्च मे वृथश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे अर्धश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताङ्गद्धाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे द्वितीयवाच्च मे द्वितीयौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे वस्थाच्च मे वस्थौही च मे उक्षा च मे वसा च मे अर्षभश्च मे वेहश्च मे अड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन आयुर्यज्ञेन कल्पेतां प्राणो यज्ञेन कल्पे शचं शन्नो अस्तद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा वृषसहस्राक्षः सहस्रपात्स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं मुदामृतत्वस्येषानायुधन्नेन तिरोहति एतावानस्य महिमातो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्योदय पुरुषः पादोऽस्येह भवात् पुनः ततो विष्णु यक्रामतो शासनान शने अभि तस्मात् विराट जायता विराजो अधिपुरुषः स जातोऽत्यर्च्यता पश्चात् भूमि मथा प्रहायत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्य सीदाज्यं गिरियुष्मग्धमशरद्धभिः सप्तास्यासन् वरिधयः त्रिसप्तसमिधः प्रताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन्नो पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुपुस्ताभिश्चित्रे वा युज्यानो अरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानि जिज्ञरे छन्दागुंसि जिज्ञरे तस्मात् यदस्तस्मात् अजायत तस्मादश्वा अजायन्ता ये केचो भयादतः गावो जिज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कतिधाप्य कल्पयन् मुखं किमस्य गौ बाहु काभूरुपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदरस्य यद्वैश्यः विभ्यां शूद्र अजायत चंद्रमा मनसो जातः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत अभ्यां भूमिर्दशस्रोत्रात् तथा लोकाम् अकल्पयन् वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसस्तु वारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवत् यदास्ते धाता
तमस्ताद्यमुदाचहारा शत्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवतीरान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवास्तानि धर्मान् प्रथमान्यासन् ते हनाकं महिमानस्य चन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भवतः पृथग्यैर्साच्च विश्वकर्मणः स्मवर्तदाति तस्य त्वष्टा विदधद्रूपमेति पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्च रतिगर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा आसनवशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ विजातम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगात भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षपर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमो ब्रह्मणे नमोऽस्मद्गये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचकं समयतु अन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शुचकं समयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचकं समयतु पृथिवी शान्तिरन्तरिक्षकं शान्तिर्यौ शान्तिर्दिशः शान्ति रवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापशान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ॐ सन्त्वासिञ्चामि यजसा प्रजामायद्धनं च ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ एते सहस्रमयुतं वाचा मृत्याय हन्तवे तां यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थरसर्त्रोमा विशाष्टकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्य
मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धता दीर्घमायुः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये वसुपतये नमो नमः ओं भद्रद्राय प्रजयसे मीढस्तराय सत्यसे गोसे मसन्तमकमहते ओं गौरीमिमाय शरणार्गच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमेभ्यो मन्नो ओं शान्तिः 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 ओं नमः शिवाय ओं श्री दुर्गायै नमः ओं जातवेदसे सुनवां सोममराति यतोऽन्तः वेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकाय तनयाय संयोः विश्वारुणो दुर्गः जातवेदः सिन्धुर्ननावा दुरिता पुरुषी अग्ने अत्रिमन्मनसा प्रणानोऽस्माकं बोध्यविता तनूनां प्रतनाजितगुं सहमानमुग्रमग्निगुं परमात्सधस्थातु सनः परिषदति दुर्गाणि विश्वाक्षामद्देवातिरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकाय तनयाय संयोः विश्वारुणो दुर्गः जातवेदः सिन्धुर्ननावा पुरुषी अग्ने अत्रिमन्मनसा प्रणानोऽस्माकं बोध्यविता तनूनां प्रतनाजितगुं सहमानमुग्रमग्निगुं परमात्सधस्थातु सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्योध्वरेश सनाच्छहोता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभर्जष्टमयजोनिषिक्तन्तवेन्द्र विष्णो रणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयातु श्रीरुद्राय नमः श्रीरुद्राय नमः ज्येष्ठाय नमः वस्त्रं समर्पयामि वस्त्रार्धमुष्पं समर्पयामि श्रेष्ठाय नमः उपवेदार्धमुष्पं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धान् धारयामि कलविक्रणाय नमः अक्षतान् समर्पयामि करविक्रणाय नमः अक्षतान् समर्पयामि बलविक्रणाय नमः पुष्पं समर्पयामि ओं भवाय देवाय नमः ओं सर्वाय देवाय नमः ओं ईशानाय देवाय नमः ओं पशुपतेर्देवाय नमः ओं रुद्राय देवाय नमः ओं उग्राय देवाय नमः ओं भीमाय देवाय नमः ओं महते देवाय नमः ओं भवस्य देवस्य पत्न्यै नमः ओं सर्वस्य देवस्य पत्न्यै नमः ओं ईशानस्य देवस्य पत्न्यै नमः ओं पशुपतेर्देवस्य पत्न्यै नमः ओं रुद्रस्य देवस्य पत्न्यै नमः ओं उग्रस्य देवस्य पत्न्यै नमः ओं भीमस्य देवस्य पत्न्यै नमः ओं महतो देवस्य पत्न्यै नमो नमः ओं नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः प्रार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय
च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इर्ण्याय च प्रवथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसत्याय च दस्याय च नमः शुष्क्याय च हृत्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णशत्याय च नमो पगरमाणाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्रिकेभ्यो देवानागुं हृदयेभ्यः नमो विक्षीणकेभ्यो देवानागुं हृदयेभ्यः नमः विचिन्वत्केभ्यो देवानागुं हृदयेभ्यः नमः आनुर्हतेभ्यो देवानागुं हृदयेभ्यः नमः आमीवत्केभ्यो देवानागुं हृदयेभ्यः ॐ द्रापेऽन्धस्तदे दरिद्रन्नेललोहिता ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हरण्याय नमः हरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ सर्वाय नमः ॐ सर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गत्व स्थापयति पाणिमन्त्रं पवित्रम् ॐ नमः शिवाय श्रीरुद्राय नमः ॐ बलाय नमः ॐ श्रीरुद्राय नमः बलाय नमः धूपमाघ्रापयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि अथ नैवेद्यम् नैवेद्यम् ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यन्वर्तेन प्रसिञ्जामन्तमस्तमृतावस्तरमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामी नमः पदवीफलपूर्वक नारिकेलफला निवेदयामि प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि मृदाविधानमसि उत्तरापोषणं समर्पयामि हस्तो पादौ प्रक्षालयामि ख्यष्ठाचमनीयं समर्पयामि मनोन्मनाय नमः श्रीरुद्रप्रीतये मनोन्मनाय नमः श्रीरुद्रप्रीतये ताम्बूलार्धं क्षतान् समर्पयामि अघोरेभ्यः इति नीराजनम् ओम अघोरेभ्यो घोरेभ्यो घोरेभ्यः नमस्ते रुद्ररूपेभ्यः श्रीरुद्राय नमः कर्पूरानंद मंगल दिव्य वैभव नीराजनं दर्शयामि नीराजनान्तरं श्रद्धाचमनीयं समर्पयामि हर नमः पार्वतीपतये हर हर महादेव हर गोविंद गोविंद
श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। श्री रुद्राय नमः। अघोरेभ्यः नीराजनं दर्शयामि। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम धाता प्रस्ताद्यमुदाजहारास्त्र प्रविद्वान् प्रतिशस्त्रस्रः तमेव विद्वान् अमृतः भवति राण्यः पन्था अयनाय विद्यते। ओम गौरी माजसरक्षत्येकपदी ध्रुवदी सा चतुष्पदी अष्टापदी नवपदी बभूवसी सहस्राक्षरा परमेभ्यमन्नराजाधिराजाय प्रसक्त्य साहिने नमो वयं वै श्रवणाय ब्रह्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरार्नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वयैकस्त्वं सत्कारस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदापः ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुवरो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। हर नमः पार्वतीपतये हर हर महादेव हर। श्री रुद्राय नमः। ओम ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः। तद्रुद्राय प्रचेतसे मीढुष्टमाय दत्यसे गोचे वसन्तमगुं हृदे गौरीमिमाय श्रीरानितक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवसी सहस्राक्षरा परमेभ्योऽमन्न। श्रीरुद्राय नमः। वेदोक्त दिव्य स्वर्ण मंत्र पुष्पांजलिं समर्पयामि। नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो। दानि पापानि जन्मान्तरकृतानि च तानि प्रत्यक्षपदे ओ भूर्भुवस्सुवराप ओम। श्री रुद्राय नमः। पाताल भोगेश्वराय नमः। कृन्दयते पत्तीनां पतये नमो नमः। कृत्स्नवीताय धावते सत्त्वनां पतये नमः। ओम नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः। ककुभाय निशङ्किने स्तेनानां पतये नमो नमो निशङ्किन विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्री रुद्राय नमः। ओम एकदन्ताय नमः। ओम कपिलाय नमः। गजकर्णकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। विघ्नराजाय नमः। अंगनाधिपाय नमः। ओम धूमकेतवे नमः। अंगनाध्यक्षाय नमः। फालचंद्राय नमः। ओम गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। ओम हेरम्बाय नमः। स्कन्दपूर्वजाय नमः। सर्वसिद्धिप्रदायकाय नमः। ओ भूर्भुवस्सुवराप ओम। तये नमो नमः। अलङ्करणार्थक्षतैः पुष्पैः पूजया। श्री रुद्राय नमः। पाताल भोगेश्वराय नमः। पाताल भोगेश्वर स्वामिनः आरती परमेश्वरी समेत आलय परिवाराधिष्ठान देवता समेत श्री मौद्गल्य महर्षिणः श्री पाताल भोगेश्वर स्वामिने नमो नमः। श्री रुद्राय नमः। ओम स्वामिनः त्र्यम्बके जामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्थापनमुद्रान्तर्शयित्वा ॐ पीठमभ्याधारशक्ये नमः। कूर्माय नमः। वराहाय नमः। अनन्ताय नमः। दिग्गजेभ्यो नमः। प्राक्द्वारे द्वारे श्री नमः। धात्रे नमः। धात्रे नमः। दक्षिणद्वारे द्वारे श्री नमः। चण्डाय नमः। प्रचण्डाय नमः। पश्चिमद्वारे द्वारे श्री नमः। बलाय नमः। प्रबलाय नमः। मध्ये उत्तरद्वारे द्वारे श्री नमः। बलाय नमः। प्रबलाय नमः। मध्ये च शक्ये नमः। मायाशक्ये नमः। क्रियाशक्ये नमः। दुर्गाय नमः। गणपतये नमः। क्षिञ्चेत्रबालगं मध्ये श्वेतद्वीपाय श्वेतद्वीपमध्ये
कल्पवृक्षाय नमः कल्पवृक्षस्य हस्तादत्र सिंहासनामर्त्र सिंहासनस्य श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। ओम श्री रुद्राय नमः। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं प्रभारतमिव बन्धनान् मृत्योर्मुक्षि यमामृतादौ स्वामिनः सद्योजातं प्रपद्यामि इत्यावाहयामि। ओम सद्योजाताय वै नमो नमः इत्यासनं समर्पयामि। भवे भवेन श्रीरुद्राय नमः। पादयोः पाद्यं समर्पयामि। अतिभवे भव स्वामामस्तयोर्घ्यं समर्पयामि। भगवद्भवाय नित्याचमनीं समर्पयामि। वामदेवाय नमः। स्नानं समर्पयामि। ज्येष्ठाय नमः। वस्त्रं समर्पयामि। श्रेष्ठाय नमः। उपवीतं समर्पयामि। रुद्राय नमः। आभरणं समर्पयामि। ओम श्रीकालाय नमः। ओम श्रीकालाय नमः। गन्धान् धारयामि। कालाय नमः। गन्धान् धारयामि। कलविकरणाय नमः। ओम इत्यक्षतान् समर्पयामि। ओम भवाय देवाय नमः। सर्वाय देवाय भीषणाय देवाय नमः। वैश्वदेवाय देवाय मुद्राय देवाय नमः। उग्राय देवाय नमः। भीमाय देवाय नमः। देवाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। ओम श्रीरुद्राय नमः। ओम बलाय नमः। परिमलधूपमाघ्रापयामि। ओम यत्पुरुषं यदधोगतधाव्यकल्पयन्नमुखङ्किमस्य कौ बाहु कावुरो पादाविष्येते। ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः वद्भ्यागुं शूद्रो अजायत। श्रीरुद्राय नमः। ओम बलाय नमः। दीपं दर्शयामि। साक्षात् प्रत्यक्ष दीपं दर्शयामि। बलप्रमथनाय नमः। साक्षात् प्रत्यक्ष दीपं दर्शयामि। सर्वभूतदमनाय नमः। काले नैवेद्यं नमः। ओम अथ नैवेद्यं भर्गोदेवस्य महेधियजनः प्रचोदयातु। सत्यं वक्तेन प्रशंसामर्थं संप्रतमस्त्रमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः। अदलीफलपूर्वक नारिकेलशुक्रान् निवेदयामि। प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा स्मानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृताभिधानं सततभोजनं समर्पयामि। हस्तपादौ प्रक्षाल्य मुखे शुद्ध आचमनीयं समर्पयामि। मनोन्मनाय नमः। श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिने नमो नमः। ताम्बूलं समर्पयामि। सर्वनामन्तरं शुद्ध आचमनीयं समर्पयामि। अथ नीराजनं पातालभोगेश्वर स्वामिने नमः। शुद्धाचमनीयं समर्पयामि। नमस्करोमि। हर नमः पार्वतीपतये। हर हर महादेव। हर लक्ष्मीरमणवरद गोविन्द गोविन्द। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु। श्रीरुद्राय नमः। वेदोक्तद्रव्यसुवर्णमन्त्र पुष्पाञ्जलिं समर्पयामि। ओम ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवमात्मप्रदक्षिणपूर्वक नमस्कारान् समर्पयामि। अनेन श्रीरुद्रप्रीतया अर्चनं कृतवान् सर्वात्मकफलं श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिनः दिव्यचरणारविन्दार्पितमस्तु। अनेन पुनः पूजां करिष्ये। ओम श्रीरुद्राय नमः। ओम सद्योजातं प्रपद्यामि इत्यावाहयामि। सद्योजाताय वै नमः। नित्यासनं भवेन इति पादयोः पाद्यं समर्पयामि। भवे भव स्वामस्ति अर्घ्यं समर्पयामि। भगवद्भवाय नित्यासनं समर्पयामि। देवाय नमः। श्रीरुद्राय नमः। ओम विग्रहदेवलोकनमस्ते प्रभवायास्ते शास्त्रमेतजाम्यमस्मन्निव बन्धुताः। श्रीरुद्राय नमः। श्रीरुद्रस्यानुष्ठुप्छन्दः चन्द्रसमूर्तिस्वरूपो योऽसावादित्यः पवनपुरुषस्य रुद्राग्निकरतसारमायां कायागं श्रीरुद्राभिषेकेन योगः। ओम सकलस्य श्रीरुद्राध्याय यस्या श्रीरुद्रो देवतायिका गायत्री छन्दः तिस्रः प्रभः तस्य पङ्क्तयः सप्तानुष्ठुभः विवेचनित्यो परमेश्वरी श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिनः प्रीत्यर्थभस्माभिषेकाध्ययन योगः। ओम नमः शम्भवे च अग्निहोत्रात् प्रेङ्गुष्ठाभ्यम योगभवे च दर्शवर्णमासात्मदर्शरी भैरमश्चन्द्राय च चातुर्मास्यात्मने मध्यमाभ्यर्मविस्तराय च नरूढवशमन्धाक्षणानामिका शिवाय च ज्योतिष्ठमात्मने कनिष्ठिकाभ्यर्म शवत्राय च सर्वप्रत्वात्मने कर्दमुष्टाभ्यर्मणं शम्भवे च अग्निहोत्रात्मने हृदयाय नमः योगभवे च दर्शवर्णमासात्मने
सरस्वः नमः श्रीन्द्राय च चातुर्मास्यात्मने शिखाय विशुद्धमयस्कराय च निरूढवशवृन्दात्मने पूजाय नमः शिवाय च जिगीतोष्टमात्मने त्रत्रयाय भूषणे समकराय च सर्वकृतात्मनास्त्राय फटु भूर्भुवस्वरविदिग्बन्धः ध्यानम् ॐ आपातारणभस्थलान्तभुवनब्रह्माण्डमा विस्फरज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाग्रतरक्रमीशमनिसमृद्रानुवाकाञ्जबन्ध्याये दीप्सितसिद्धये धृतिवतम् विप्रभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसदहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कबद्धाः कलितशशिकलाश्चण्डको दण्डहस्ताः त्र्यक्षार्द्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तसौख्यम् ॐ श्रीरुद्राय नमः ॐ श्रीरुद्राय नमः ॐ शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे धनश्च मे धृतश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे दूश्च मे ज्ञात्रश्च मे सूश्च मे प्रसूश्च मे वीरश्च मे भयश्च मे अर्धञ्च मे अमृतश्च मे लक्ष्मञ्च मे नामयश्च मे श्रीवासश्च मे दीर्घायुष्मञ्च मे नमश्चञ्च मे भजञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे ॐ शान्तिः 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 ॐ श्रीरुद्राय नमः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इष शिवतमा शिवं बभूवते धनुः शिवाशरव्या यात वतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवातन्तमयादिनिसन्ताभुजाकुशीः यामुसिन्दिसन्तहस्ते विद्भरस्वस्तरे शिवाङ्गरित्रताम्बुर्माहिपुंसीः पुरुषं जगतु शिवेन वदसात्वादरिसाक्षावदामसि यथा नः सर्वमिज्जगतलक्ष्मगुं सुमना असतु अध्यवोचदधिवक्ता प्रथमोदयीर्योऽभिषपु अहीवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्य मङ्गलः ये चेमागुं रुद्रा अभितो दृक्षश्रिताः सहस्र शोभै सागुंहेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुद हार्यः उतैनं विश्वभूतान्य सदृष्ट्वा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्च धन्वनस्तवम्भयो रात्रियोज्यां याश्च ते हस्त इषवः पराता भगवो बपा अवतत्यधनुस्वगं सहस्राक्षसते सुते निशीर्य शय्यानामुखा शिवो न सुमनाभवात् विद्यन्धनस्तपर्दिना विषयोपानवागुम्पुतात् अनेशन्नस्येषव आधुरस्य निषन्दति याते हे शर्मे विष्टमहस्ते बभूवते धनुः तयास्मान् विश्वकस्त्वम यक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यपिशुधस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय
कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघापुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीघ्रियाय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगद्भाय च नमो जघन्याय च बुध्नियाय च नमः स्वभ्याय च प्रतिसर्ग्याय च नमो व्याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च वभिञ्जते च नमो वर्मिणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च लीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः पूप्याय च वट्याय च नमो वृष्याय च नमो मेघ्याय
सूर्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वात्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रभत्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च वृत्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पग्रमाणाय च विघ्नते च नमः आक्षितते च प्रक्षितते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनां माभेर्मा रोमो येषां किञ्चन ममतु याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडति वसे इमागुं रुद्राय तवसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमुनराय चे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानोऽर्धतं मान उक्षन्त मुत मान उक्षितं मानोऽवधीः पितरं मोत मातरं प्रिया मानस्तनुवो रुद्ररीर्षः मानस्त्वकेतनगे मान आयुषि मानो गोषु मानो अश्वे शरीर्षः वीरान् मानो रुद्रभामितोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ते बोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षासुनाथ च देव ब्रो यथा च नः शर्म यच्छ विबर्हाः स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीम मुपहत्रमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामखवद्भ्यस्तनुष्वभीढ्वस्तोकाय तनयाय मृडय मेढस्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयतन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विगृत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखा पृथ्वी सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषागं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यग्नवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये वथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वा धन्वानि तन्मसि ॐ
असौ ओम सहस्राणि सहस्रधा बाहुवस्तव हेतयः तासाम् ईशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो यद्राधिभूम्याम् तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवकं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवात् विलोहिताः ये भूतानामधिपतयो शिखासक्कवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु विवतो जनानो ये पथाम्बथिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति सर्वावन्तो निशङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने धन्वानि तन्मसि ओम नमो रुद्रेभ्यो ये पृथिव्यान्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न प्रणयञ्चते यद्विष्णोयश्च न द्वे स्थितं भो जम्भे दधामि त्रयम्बकं यजामहे सुबद्धं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ये ते सहस्रमयुतं वासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम अग्नाविष्णो सजोषसेमा वर्धन्तवाङ्गिरः पुण्यैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धैर्यश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतिं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे रक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ओम नमः शिवाय ध्यैष्ठ्यं च माध्यवत्यं च मे मन्युश्च मे भ्रामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मे अर्थं च मे अध्यश्च मे गुप्तं च मे गुप्तिश्च मे मतिश्च मे सुमतिश्च मे ओम शं च मे मजश्च मे प्रज्ञं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भवश्च मे द्रविणं च मे गन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च महर्तं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ओम ऊर्च मे सुमृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सिद्धिश्च मे सपीतिश्च मे वृषश्च मे वृष्टिश्च मे जैत्रं च मे औद्धत्यं च मे रयश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे बहु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे पूयवाश्च मेन्नं च मे क्षुच्च मे बृहदश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ओम शांति शांति शांतिः ओम नमः शिवाय तत्संयोरामृणीमहे गात्रं यज्ञाय गात्रं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा वृषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्
पुरुष विवेदकं सर्वं यद्भूतं यत्सभव्यं तामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातो ज्यायागुष्टपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येहा भवात् पुरः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायता विराजोऽध्यपुरुषः स जातात्यरिच्यता पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्पतां सन्तस्य सीदाच्यं ग्रीष्म युद्धमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधा कृताः देवा यज्ञं तन्वानाः अबद्धरन् पुरुषं पशुं तयज्ञं बर्हिष प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः अमृतं प्रसदाच्यं वसोपस्ताश्चक्रे वायुज्ञानो अरण्यां ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजुस्तस्मादजायता तस्मादश्वाजायन्ता एके च भयादतः गावः यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिताद्य कल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः प्रभ्यागुं शूद्र अजायता चंद्रमा मनसो जातः सूर्यो जायता मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायता नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तता पद्भ्यां भूमिर्दिशस्रोत्रातो तथा लोपागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि चित्य धीरः नामानि कृत्वा भिवतम यदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनाकं महिमानस्य चिन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजान्नमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वमधिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ जातवेदसे सुनवाम सोममराति यतो निदः त्रिवेदः सनः परुषदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वात् पूश्च पृथिवी बहुला न उर्वी भवातोकाय तनयाय संयोः विश्वान्नो दुर्गः जातवेदः सिन्धुं ननाव दुरिताति परिषि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तरूणां प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थातु
सनः परुषदिति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताग्निः प्रद्राशिकमीड्यो अध्वरेषु सनात्सहोता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवत् पिप्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्र विष्णो रणुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तान् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनुभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिश्च नेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं शमयतु अंतरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः ॐ सद्वासिजामयजुषा प्रजामायुद्धनं च ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ एते सहस्रमयुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां गृद्धिरसृद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः गौरीमिमाय शरणानि गच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवसि सहस्राक्षरा परमेद्योमन्न हर नमः पार्वतीपतये हर हर महादेव हर ॐ नमः शिवाय श्रीरुद्राय नमः ओं ज्येष्ठाय नमः वस्त्रं समर्पयामि ओं ज्येष्ठाय नमः वस्त्रं समर्पयामि ओं श्रेष्ठाय नमः उपवीतं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि ओं रुद्राय नमः आभरणं समर्पयामि ओं कालाय नमः ओं कालाय नमः ओं कालाय नमः गन्धान् धारयामि ओं कलविकरण
नमः इत्यक्षतान् समर्पयामि। ओम भवाय देवाय नमः। ओम सर्वाय देवाय नमः। ओम ईशानाय देवाय नमः। ओम वसुपतेर्देवाय नमः। ओम रुद्राय देवाय नमः। ओम उग्राय देवाय नमः। ओम भीमाय देवाय नमः। ओम महते देवाय नमः। ओम भवस्य देवस्य पत्न्यै नमः। ओम सर्वस्य देवस्य पत्न्यै नमः। ओम ईशानस्य देवस्य पत्न्यै नमः। ओम वसुपतेर्देवस्य पत्न्यै नमः। ओम रुद्रस्य देवस्य पत्न्यै नमः। ओम उग्रस्य देवस्य पत्न्यै नमः। ओम भीमस्य देवस्य पत्न्यै नमः। ओम महतो देवस्य पत्न्यै नमो नमः। ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च शून्याय च नमः प्रण्याय च पर्णशज्याय च नमो पगुरमानाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यः नमो क्षीणकेभ्यो देवानां हृदयेभ्यः नमो चिन्वत्केभ्यो देवानां हृदयेभ्यः नमः आनर्हतेभ्यो देवानां हृदयेभ्यः नमः आमीवत्केभ्यो देवानां हृदयेभ्यः। ओम नमः शिवाय। ओम बलाय नमः। ओम बलाय नमः। प्रत्यक्ष प्रज्वलित दीपं दर्शयामि। प्रत्यक्ष प्रज्वलित दीपं दर्शयामि। धूप दीपांतरं शुद्ध आचमनीयं समर्पयामि। काले नैवेद्यं ददाति। श्री रुद्राय नमः। ओम भूर्भुवस्वाः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं वर्तेरप्रशंसामृतं स्मृतोऽवस्त्रमसि। ओम श्री आलय परिवार देवता समेत श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। कदली फल नारिकेल शकल शुष्क खर्जूर शुष्क द्राक्षा निवेदयामि। ओम नमः शिवाय। ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा मदानाय स्वाहा समानाय स्वाहा। मध्ये मध्ये पानीं समर्पयामि। अमृतावधान सूत्रावचनं समर्पयामि। हस्तवद वृक्षं खे शुद्ध आचमनीयं समर्पयामि। ओम मनोन्मनाय नमः। ओम नमः शिवाय। ओम मनोन्मनाय नमः। श्री रुद्राय नमः। मनोन्मनाय नमः। ताम्बूलं समर्पयामि। चरवनानन्तरं शुद्ध आचमनीयं समर्पयामि। अघोरेभ्यः इति नीराजनम्। ओम नमः शिवाय। अघोरेभ्यः इति नीराजनम्। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। ओम नमस्करोमि। श्री रुद्राय नमः।
श्रीरुद्राय नमः कर्पूरामृतद्रव्यवैभवनिराजं दर्शयामि श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय ब्रह्मणे समे कामान् कामकामाय वह्किं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्परात्मः तत्सत्यभूतेषु गुहायां विश्वमूर्तिषु त्वयज्ञस्त्वं शक्तारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपोज्य वीरसौमतं ब्रह्म भूर्भुवस्सुवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वेदोक्तदिव्यस्वर्णमन्त्रं पुष्पाञ्जलिं समर्पयामि ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम नमः शिवाय श्रीरुद्राय नमः वेदोक्त दिव्य स्वर्णमंत्र पुष्पाञ्जलिं समर्पयामि भावनया आत्म प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि ओम छत्रचामराग सर्वोपचार पूजां समर्पयामि नमः ओम नमः शिवाय ओम नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः अनेन श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर श्री रुद्राय नमः पाताल भोगेश्वराय नमः श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः कर्पूरानंद मंगल दिव्य वैभव नीराजनं दर्शयामि नीराजनान्तरं शुभ्राचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वती पतये हर हर महादेव हर बन्धार्थयामम् ओम आपातारण्यस्थलान्त भुवन ब्रह्माण्डमा विस्फुरज्योतिस्फाटिकलिङ्गमौलि विलसत् पूर्णेन्द्रवान्तामृतैः श्लोकामृतलोकमीशमनिसमुद्रान्वाकाञ्जपन्न धियायेदीप्सितसिद्धये धृजगतं विप्रभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहा भसदेह मरुचा भासमाना भुजङ्गैः कण्ठे कालाः कवर्गाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषा प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्री रुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ओम नमः शिवाय श्री पार्वती परमेश्वरी समेत ओम श्री पाताल भोगेश्वर स्वामिने नमो नमः ओम शंच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भगश्च मे त्रिविनश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे वंशश्च मे ज्ञात्रश्च मे सूश्च मे प्रसूश्च मे सूरञ्च मे रजश्च मे अर्जञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओम शांति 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 ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमंजव उदोषे नमः नमस्ते अष्टधन्वने भावभ्यां ते नमः यात यशस्वतमा शिवं बभूवते धनुः शिवासरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तयानस्तनुवासन्तमया गिरिशन्ताभिषाकुषी यानुषिञ्जरिसन्तहस्ते धर्ष्यस्तवे शिवाञ्जरित्रतां कुर्माभिपुंसि पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिच्छगदयक्ष्मगुं सुमना असतु अभ्यवोददशवक्ता प्रथमोदयिव्योऽक्षतु अभिगुश्च सर्वाञ्जभयं सर्वा आस्तयातधान्यः असौ यस्ताम्रवर्णकबभ्रस्सुमङ्गलः देवमाकुन्द्राभितो विश्वश्रुतास्तः वै इमदे असौर्यो उदर्पतिनीलपुरीभोग्नोरिकः उदैनन्दोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सर्विश्वामुदयातिनः नमो अस्तनीलग्रीवाय सहस्राक्षाय मेषिषे अथो ये अस्य दत्त्वा नमोदन्तेभ्यो परं नमः नमं च धन्वस्तुम्भयोरात्रियोऽस्यात् यास्ततयः सविषवः परासा भगवोपपात् अवदत्यसनस्वं सहस्राक्षसुते शुभे
नित्यज्ञ संज्ञानां मुखा शिवोनः सुमना भव विस्कन्धनः कपर्दिनो विसर्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वरे परिते धन्वनो हेतिरस्मान् वृणप्ति विश्वतः अथो य इषुभिस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय ॐ सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनाम्ये विशान्तये नमो नमो दक्षेभ्यो हरिकेशेभ्यः पशूनाम्पतये नमो नमः सत्पिञ्जराय त्वसीमते पथीनाम्पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम्पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम्पतये नमो नमः सत्पिञ्जराय त्वसीमते पथीनाम्पतये नमो नमो भवस्य हेत्यै जगताम्पतये नमो नमो रुद्रायातताविने क्षेत्राणाम्पतये नमो नमः सूताय हन्त्याय मनानाम्पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम्पतये नमो नमो मन्त्रिणे वानुजाय कक्षाणाम्पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनाम्पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनाम्पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम्पतये नमः ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनाम्पतये नमो नमः ककुभाय निषङ्गिने स्तेनानाम्पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम्पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम्पतये नमो नमो निचेरवे परिचरायारण्यानाम्पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णताम्पतये नमो नमो सिमभ्यो नक्तञ्चरभ्य प्रवृन्तानाम्पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानाम्पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्धियन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्धाय च नमो जघन्याय च उद्ध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे
च वरुणिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ओम नमो दुन्दभयाय च हनन्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निसंगिने चेषधिमते च नमस्तीक्षणे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लाट्याय च नमः शिष्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ओम नमः हिरण्याय च प्रवत्स्याय च नमः किपुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागंसप्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वर्णशत्याय च नमो पवरमाणाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्रिकेभ्यो देवागुंहृतयेभ्यो नमो विच्छीनकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम द्रापे अंधसस्पते दरिद्रन्ने ललोहिता एषां पुरुषाणाम् एषां पशूनां माभेर्मा रोमो एषां किञ्चन ममतु याते रुद्रशिवातनो शिवा विश्वाः भेषजी शिवार्द्रस्य भेषजी तजानो मृडजीवसे इमाकुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मुनिराय च पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽर्धकं मान उक्षन्त मुतमान उक्षितं मानवधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषरीरिषः वीरान् मानो रुद्रभावितोऽवधीरः विस्मन्तो नमसा विधेमते आरात्ते गोधन उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च च देव ब्रूह यथा च न शर्म यच्छ विबरुहा सहस्रगङ्गत्तसदैवानमृतन्न भीम मुपहत्रमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः पर्णो रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरथायोः अवस्थिरा मुखवद्भ्यस्तनुष्व मेढवस्त्वकायतनयाय मृडया मेढस्तमशिवतमशिवो नः सुमना परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मिन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयो जनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयावशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु
पिबतो जुनानो ये पथाम्बधिरक्षय ऐलवृदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निसंगिणः य एतावन्तश्च भूयाय पुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो अद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये द्वियेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते जन्तुष्मोयश्च नो द्वेयस्थितं वो जम्भे दधामि ॐ त्र्यम्बके यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ॐ एते सहस्रमयितं पाशा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसृद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोऽं ॐ अग्ना विष्णो सजोषसे मावद्भन्तवाङ्गिरः युम्नैर्वाजभरागतम् ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च माधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जराच म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे हिङ्गानि च मे स्थानि च मे परूपंसि च मे शरीराणि च मे ॐ ज्ञानिश्चयं च महाधिपत्यं च मे मन्युश्च मे धामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अधीश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे समतिश्च मे ॐ शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयं च मे सुषा च मे सुदिनं च मे ॐ शान्तिः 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 ॐ गच्छन्यो रावणीमहे गातं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वाप्यतिष्ठत्तशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनाद्रोहति एतावानस्य महिमातो ज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामच्छासनान् शने अभि तस्मात् विराट जायता विराजोऽधिपूरुषः स जातोऽत्यरिच्यतांश्च भूमि मथा पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म युद्धमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं
तयज्ञं बर्हिषु प्रोक्षन्न पुरुषञ्जातमग्रतः तेन देवाय जुन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः संहृतं प्रसदाज्यं पशुपुस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अर्थः सामान्यजज्ञिरे छन्दापुंसजज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादस्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यदधुः कथिथाप्यकल्पयन् मुखं किमस्य कौ बाहु काबुरूपादा उच्येते ब्राह्मणोऽस्यंखमासीत् बाहुराजन्यः पृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दशश्रोत्रादु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनु यदास्ते धाता पुरस्ताद्यमुदा चहार शक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयतन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च वप्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः सामे शान्ता शुचकुं शमयतु अन्तरिक्षकुं शान्तं दद्वायुना शान्तं तन्मे शान्तकुं शुचकुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचकुं शमयतु पृथिवी शान्तिरन्तरिक्षकुं शान्तिर्द्यौ शान्तिर्दिशः शान्ति अवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः न मित्रः संवरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्माम
तद्वक्तारमवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ रमयुतं वासा मृत्योमर्त्याय हन्तवे तां यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः ॐ त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् श्री ॐ नमः शिवाय ॐ ज्येष्ठाय नमः श्रीरुद्राय नमः वस्त्रं समर्प्य श्री गन्धां धारयामि ओम भीमस्य देवस्य पत्न्यै नमः महदो देवस्य पत्न्यै नमो नमः निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः ओम सुवर्णाय नमः ओम सुवर्णलिङ्गाय नमः ओम दिव्याय नमः ओम दिव्यलिङ्गाय नमः ओम भवाय नमः ओम भवलिङ्गाय नमः ओम सर्वाय नमः ओम सर्वलिङ्गाय नमः ओम शिवाय नमः ओम शिवलिङ्गाय नमः ओम प्रथमं शैलपुत्र्यै नमः द्वितीयं ब्रह्मचारिण्यै नमः तृतीयं चन्द्रघण्टायै नमः कुष्माण्डे चतुर्थकार्यै नमः ओम पंचमं स्कन्दमात्रे नमः षष्ठं कात्यायन्यै नमः सप्तमं कालरात्र्यै नमः अष्टमं महागौर्यै नमः नवमं सिद्धिदात्र्यै नमः श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै नमो नमः ओम श्रीरुद्राय नमः ओम उमारुद्राय नमः सदार्थं कदलीफलपूर्वक नारिकेल चक्रपूर्वक शुष्क खज्जूर समेत शुष्क द्राक्षान्नवेदयं प्राणाय स्वाहा पानाय स्वाहा म्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि कर्पूरानंदमंगल दिव्य वैभव निराजनंद्रशयामि निराजनांतरे शुद्धाचर्यं समर्पयामि नमस्करोमि ओम श्री